तस्य नमो नमः। नमो जगत्प्रतिष्ठाय देवकृते नमो नमः। जा देवी सर्वभूतेषु विश्वमायेति संस्थिता नमस्तस्यै नमस्तस्यै जा देवी सर्वभूतेषु चित्तमत्यभिधीयते नमस्तस्यै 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 नमो नमः। जा देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। जा देवी सर्वभूतेषु मित्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु चित्तरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। जा देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै नमस्तस्यै नमो नमः। सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै नमस्तस्यै